नमस्सर्वेभ्यः अस्माकं समासवर्गे भवतां सर्वेषां स्वागतं। विषयः अस्ति उपपदसमासः इति विषयः अनुवर्तते। तर्हि उपपदम् अतिङ् इति सूत्रेण उपपदसमासः विधीयते। तत्र उपपदसंज्ञकस्य कृदन्तेन प्रातिपदिकेन समासः भवति उपपदम् अतिङ् इति सूत्रेण। तर्हि उपपदसंज्ञा कुत्र भवति इति ज्ञातुं तत्र उपपदं सप्तमी सम् इति सूत्रम् अस्माभिः दृष्टम्। इत्युक्ते तृतीयाधिकारे यत्र तत्र उपपदं सप्तमी सम् इति सूत्रमस्ति, धातोः इति अधिकारे धातोः 3191 इति आरभ्य 91तमं सूत्रमस्ति। तस्मात् आरभ्य तृतीयाध्यायस्य प्रथमपादे धातोः इति अधिकारे यानि सूत्राणि सन्ति तत्र सप्तम्यन्तं पदं वर्तते चेत् सप्तम्यन्तपदं पदेन निर्दिष्टं यद् पदम् उपपदसंज्ञकं भवति। तर्हि तत्र इत्यनेन धातोः अधिकारः इत्यर्थः। तत्र इत्यनेन यदा उपपदं वर्तते तदा एव धातुतः कश्चन कृत् प्रत्ययः विधीयते इति अर्थः। तत्र इति पदस्य आवश्यकता नास्ति, तथापि सूत्रे स्थापितं। यतोहि धातोः इति अधिकारः वर्तते, तस्य अधिकारः कुतः पर्यन्तम् इति ज्ञातुं शक्यते। तर्हि तस्मिन् अधिकारे यानि सूत्राणि सन्ति तत्र सप्तम्यन्तपदेन निर्दिष्टपदस्य उपपदसंज्ञा भवति इति ज्ञायते। तर्हि तत्र इति पदं किमर्थं स्थापितम् इति चेत् तत्र इति पदेन सतिसप्तमी अपि अस्माभिः अवगम्यते। तादृश उपपदसंज्ञकं पदं वर्तते चेत् धातुतः कश्चन कृत् प्रत्ययः विधीयते इति अस्माभिः ज्ञायते। तदर्थम् अस्माभिः एतत् सर्वं दृष्टं। कर्मणि अण् इति सूत्रम् उदाहरणरूपेण वयं पश्यामः चेत् तत्र कर्मणि अण् इत्यत्र कर्मणि इति पदं सप्तम्यन्तं पदं। कर्मणि अण् इति सूत्रं धातोः अधिकारे वर्तते। तत्र कर्मणि इति पदं सप्तम्यन्तपदं, तेन निर्दिष्टः अर्थः अस्ति कुम्भः इति अर्थः। तादृशकुम्भः इति पदार्थस्य वाचकपदम् अस्ति तत्र आनुपूर्वी कुम्भ इति आनुपूर्वीपदं, तस्य एव उपपदसंज्ञा भवति। तर्हि कुम्भं करोति इत्यत्र कुम्भम् इति पदस्य उपपदसंज्ञा भवति। तादृशपदं वर्तते चेत् एव कृधातुतः अण् प्रत्ययः धातुतः अण् प्रत्ययः भवति। तर्हि उपपदं नास्ति चेत् तत्र कृधातुतः अण् प्रत्ययः न भवति। यदि तत्र इति पदं सूत्रे नास्ति चेत् तदानीं तत्र उपपदं वर्तते वा न वा धातुतः अण् प्रत्ययः भवितुम् अर्हति। तदानीं कारः इति शब्दः अनिष्टरूपम् आपद्यते। तथा मास्तु इति कृत्वा अनेन सूत्रेण कारः इति पदं न लभ्यते। कारः इति पदं भिन्नेन सूत्रेण लभ्यते वा इति चेत् तत्तु भिन्नवार्ता, परन्तु अनेन सूत्रेण कारः इति पदं न लभ्यते। तत्र उपपदं वर्तते चेदेव धातुतः अण् प्रत्ययस्य विधानं भवति इति तत्र अस्माभिः एतत् सर्वं दृष्टम्। ओके, तदनन्तरम् अस्माभिः दृष्टं यत् तृतीयाधिकारे यत्र सप्तम्यन्तं पदमस्ति सर्वदा सप्तम्यन्तं पदम् उपपदमेव भवेत् इत्यपि नियमः नास्ति। अतः प्रसङ्गं दृष्ट्वा एव वयम् अवगन्तुं शक्यते। तत्र सप्तमी विभक्तेः तत्र चतुर्धा विभागः वर्तते, निमित्तसप्तमी, परसप्तमी, विषयसप्तमी, उपपदसप्तमी इति। अतः अत्र प्रसङ्गम् अनुसृत्य कीदृशसप्तमी इति निर्णीय एव वयं ज्ञातुं शक्नुमः। अत्र कीदृशसप्तमी इत्युक्ते अत्र उदाहरणरूपेण हरतेर्धृतिर्नातयोः पशौ इत्यत्र हरतेर्धृतिर्नातयोः इति सप्तमी द्विवचनं, पशौ इत्यपि सप्तमी अस्ति। तर्हि हरति धृति इत्युक्ते धृतिनातयोः, क्षम्यतां, हरतेः धृतिनातयोः इति सप्तम्यन्तं। धृतिनातयोः अनयोः उपपदसंज्ञा पशुः इत्यस्य अपि उपपदसंज्ञा इति वा इति चेत् न, तत्र पशुवाच्ये सति धृतिनाथ उपपदयोः तदानीं हृदतुतः इण् प्रत्ययः भवति इति अर्थः। तत्र धृति अपि च नाथ इत्यनयोः एव उपपदसंज्ञा भवति। हृ इति धातुतः कश्चन प्रत्ययः इण् प्रत्ययः। तत्र पशुशब्दस्य उपपदसंज्ञा नास्ति। पशुशब्दः अपि तस्मिन् प्रसङ्गे तत्र श्रोतव्यं, पशुवाच्ये एव एतादृशप्रक्रिया भवति। तर्हि पशु इत्यस्य इत्युक्ते पशु इत्युक्ते धृतिं हरति
इति उक्त्वा धृतिहरिः इति समस्तपदं लभ्यते। तर्हि इदानीं पशुं हरति इति कृत्वा पशुहरिः इति तादृशविवक्षा नास्ति अत्र। पशुः इति पदम् उपपदरूपेण नास्ति। अतः तृतीयाध्याये यत्र यत्र सप्तमी विभक्तिः अस्ति तत्र सर्वत्र उपपदसप्तमी इति वार्ता नास्ति। अस्माभिः ज्ञातव्यं तत्र कीदृशसप्तमी इति। चिलि लुङ्गि इत्यत्र वयं पश्यामः चेत् लुङ्गि इति उपपदसप्तमी नास्ति तत्र। लुङ्गि इत्युक्ते चिलि प्रत्ययः विद्यते लुङ् लकारे इति, तत्र तु लुङ् लकारे परे चिलि प्रत्ययः धातुतः चिलि प्रत्ययः विद्यते इति तत्र किमस्ति, परसप्तमी भवितुम् अर्हति। अतः अत्र सप्तमी विभक्तिः चतुर्था भवति। निमित्तसप्तमी, परसप्तमी, विषयसप्तमी। ओके, विषयसप्तमी इत्युक्ते मोक्षे इच्छा इति वयं वदामः चेत् तत्र विषयसप्तमी अस्ति। परसप्तमी इत्युक्ते यथा पुगन्तलघुपदस्य च इत्यनेन अथवा सार्वधातुकार्धधातुकयोः इति सूत्रं वयं पश्यामः चेत् तत्र इगन्ताङ्गस्य इकः गुणः सार्वधातुकार्धधातुकयोः, तत्र सार्वधातुकप्रत्यये परे आर्धधातुकप्रत्यये परे इगन्ताङ्गस्य गुणः इति वयं वदामः। तदानीं प्रत्ययात् साक्षात् पूर्वं तत्र किमपि कार्यं भवति इत्युक्ते तत्र सामान्यतया व्यवधानं न भवति। तदानीं परसप्तमी इति वयं वदामः। निमित्तसप्तमी इत्युक्ते अतः परस्मिन् पूर्वविधौ इत्यत्र परस्मिन् अतः परस्मिन् इत्यत्र परस्मिन् इत्यत्र निमित्तसप्तमी अस्ति। निमित्तसप्तमी सामान्यतया सर्वत्र न भवति व्याकरणेषु, केषुचित् स्थलेषु एव भवति। तत्र व्याख्यानतः विशेषप्रतिपत्तिः निमित्तसप्तमी कुत्र भवति इति कृत्वा इति चेत् व्याख्यानं दृष्ट्वा एव अवगम्यते। यथा अतः परस्मिन् पूर्वविधौ इत्यत्र विषयसप्तमी अपि अस्ति, निमित्तसप्तमी अपि अस्ति। परस्मिन् इति निमित्तसप्तमी, पूर्वविधौ इति विषयसप्तमी इति वयं द्रष्टुं शक्नुमः। इदानीं ततः अग्रे अस्माभिः पठनीयं। तत्र हरतेर्धृतिनाथयोः इति तत्तु दृष्टमासीत्। भगिनी, मम एकः प्रश्नः अस्ति। नमस्कारः। नमस्कारः भगिनी। भगिनी, अस्मिन् सूत्रे हरते धृतिनाथयोः पशो, अत्र अस्मिन् इन् इति आगच्छति इति न दत्तमस्ति न? इन् प्रत्यय विधीयते, अनुवृत्तिः भवति भगिनि। मया तु सम्पूर्णसूत्रमत्र न स्थापितम्। अनुवृत्तिः आयाति खलु। अपि धृतिनाथ ये शब्दद्वौ ये कृदन्तपदानि सन्ति। कृदन्तपदानि किं? हरते धृतिनाथयोः, तो धृतिनाथ इति यत् अस्ति एतौ कृदन्तौ आमाम् कृदन्तौ स्तः वा न वा, एतत् तु सुबन्तमस्ति। धृतिं हरति इति धृतिम् इति उपपदमस्ति, सुबन्तमस्ति। कृदन्तं भूत्वा तदनन्तरं सुबन्तं भवति वा इति तत्तु भिन्नवार्ता। अत्र कृदन्तं वा भवतु यत्किमपि भवतु, अत्र धृतिम् इति पदमस्ति, उपपदमस्ति। कारणं दृष्टवती दृ इति धातु तस्मात् धृति इति भवति। दृ धातु अर्थमस्ति हंसायाम् इति अस्ति अर्थः। अत्र दृ धातुतः तिन् प्रत्ययः भवति चेत् धृतिः इति रूपं लभ्यते। अस्तु, तत्तु भवतु, परन्तु तत्र अस्माकं अत्र कृदन्तमस्ति वा सुबन्तमस्ति कृदन्तमस्ति वा तत्र अस्माकम् अवधानं नास्ति। साक्षात् सूत्रे धृति इति पदद्वयं दत्तमस्ति, तदेव वर्तते, तदेव उपयोगं करणीयम् उपपदसंज्ञा। अत्र धृतिः कृदन्तं वा तिङन्तं वा यत्किमपि भवतु, अत्र धृतिः इति सुबन्तमस्ति, तिङन्तं नास्ति, सुबन्तमस्ति। तादृशसुबन्तम् उपपदरूपेण विद्यते चेत् धातुतः इन् प्रत्ययः भवति, हृ धातुतः इन् प्रत्ययः भवति। अस्तु, धृतिः इति पदस्य निष्पत्तिः दृ धातुतः तिन् प्रत्ययं योजयित्वा भवति वा इति तत्तु भिन्नवार्ता। तत्तु इत्युक्ते पदस्य व्युत्पत्तिः कथमस्ति इति ज्ञातुमिच्छामः चेत् तत्र वयं पश्यामः। परन्तु अत्र उपपदसमासेन सह कृदन्तं वा तिङन्तं वा इत्यत्र प्राधान्यं नास्ति। अत्र कृदन्तं वा इत्यत्र प्राधान्यं नास्ति, सुबन्तं भवेत्, तावदेव उपपदं सुबन्तं भवेत् इति क्लेशः आगतं मनसि। किन्तु हृ अपि धातुः अस्ति, दृ अपि धातुः अस्ति, नाथ अपि धातुः अस्ति, कथम्? अस्तु, इदानीम्
कृदन्तपदानि सर्वाणि तु धातुतः एव निष्पन्नानि खलु, अतः धृतिः अपि धातुतः तत् पदं धातुतः निष्पन्नम् अस्ति, परन्तु तत्र प्राधान्यं नास्ति। अत्र समासार्थं पूर्वपदम् उपपदं भवेत्, तत्तु उपपदम् अस्ति तावदेव। अस्तु। इत्युक्ते यत्र उपपदम् अतिङ् इत्यत्र अस्माभिः किम् उक्तमस्ति, उपपदसंज्ञकस्य कृदन्तप्रातिपदिकेन समासः इत्यत्र उक्तमस्ति। अत्र उपपदं कृदन्तप्रातिपदिकं नास्ति, अत्र धृतिः इति कृदन्तप्रातिपदिकं नास्ति, कृदन्तं वर्तते, परन्तु तस्मात् सुबुत्पत्तिः अपि जाता, यतोहि धृतिम् इति वदामः खलु, धृतिं हरति। अवगतं। धन्यवादः। तर्हि इदानीम् अग्रे गच्छामः। नमस्कारः भगिनी, श्रूयते वा? आमां भगिनी, प्रश्नः अस्ति। तत्र कर्मणि अण् इत्यस्मिन् कर्मणि इति वाच्यार्थः स्वीकृतः तत्र, परन्तु अत्र तु हरतेः धृतिः इति तु साक्षात् तत्र शब्दस्य वाच्यार्थः स्वीकृतः सूत्रे, तत्र भेदः अस्ति वा? इत्युक्ते कर्मणि अण् इत्यत्र कर्म इति पदं तत्र इङ्गितम् अस्ति, इत्युक्ते यस्य कस्यापि कर्मपदं कर्म इति संज्ञा भवति इत्यर्थः तत्र। इत्युक्ते कर्म इति पदम् अस्ति, तदेव उपपदं भवति इति न अर्थः तत्र। कर्मणि अण् इत्यत्र यस्य कर्मसंज्ञा अस्ति, अत्र तु साक्षात् धृतिः नातः इति पदं दत्तं, तद् इति तु संज्ञा नास्ति खलु। सत्यं सत्यं, तदेव। अस्तु, अतः तत्र सर्वत्र संज्ञा एव भवति इति नास्ति। एवं वा? अस्तु, कुत्रचित् वाच्यार्थः अपि भवितुम् अर्हति, कुत्रचित् इङ्गितम् अपि भवितुम् अर्हति वा सूत्रेषु इत्यपि मम पश्यतु। धृतिः इति अत्र पदं दत्तमस्ति, धृतिः इति पदमस्ति, वाच्यार्थः अपि धृतिः अस्ति, तस्य वाचकः अपि धृतिः एव, अतः अत्र भेदः न दृश्यते। साक्षात् धृतिः इति धृतिनाथयोः इति सप्तमी विभक्त्याम् अस्ति, अतः साक्षात् तदेव तत्र उपपदं भवति, तावदेव। अस्तु अस्तु भगिनि, परन्तु तत्र कर्मणि अन् इत्यस्मिन् तु भेदः अस्ति, तत्तु द्रष्टव्यम् अस्ति तत्र, यतोहि तत्र वाचकः भेदः अस्ति, वाच्यार्थः भेदः अस्ति तस्मिन् तु, परन्तु वाच्यार्थः एव स्वीकरणीयम् इति तु तत्र पूर्वमपि उक्तं किल, तत्र सप्तम्यन्ते यदि कर्मणि इत्यादौ वाच्यत्वेन स्थितम् इत्युक्ते तत्र सर्वदा वाच्यार्थमेव स्वीकरणीयमस्ति, यतः वाच्यार्थः भगिनि, वाच्यार्थः इत्युक्ते किम् अस्ति? वाच्यार्थः इत्युक्ते इदानीम् अहं घटः इति अहं वदामि चेत् तस्य अर्थः कः इति चेत् मम पुरतः यः पदार्थः वर्तते, घटः इति पदार्थः, तदेव वाच्यार्थः, तदेव वाच्यार्थः। वाचकम् अस्ति घटः इत्युक्ते तत्र आनुपूर्वी, गकारः गकार उत्तरवर्ति अकारः, टकारः टकार उत्तरवर्ति अकारः विसर्ग इति, तदेव तत्र पदं, तादृशपदस्य एव उपपदसंज्ञा भवति, न तु वाच्यार्थस्य। अस्तु अस्तु अस्तु, पदस्य एव उपपदसंज्ञा भवति। अस्तु भगिनि। इत्युक्ते अहं कुम्भकारः इति वदामि चेत् तत्र साक्षात् कुम्भः इति तत्र पदार्थः मम पुरतः भवेत्, तदानीं तत्र कृधातुतः अण् प्रत्ययः भवति इति अर्थः नास्ति। अत्र पदार्थः मम पुरतः अस्ति चेदेव धातुतः अण् प्रत्ययः भवति इति अर्थः नास्ति, वाच्यार्थः अस्ति एव इति न। अत्र तद् कुम्भ इति यः पदार्थः अस्ति तस्य वाचकं पदम् अस्ति, ककार उत्तरवर्ती उकारः मकारः बकारः अकारः इति यद् पदम् अस्ति तस्य एव ग्रहणम् अत्र कुम्भम् इति पदस्य ग्रहणं, कुम्भं करोति, कुम्भयोगः कृयोगः अण् इति तथा। सो वाच्यार्थः भवेत् इति न, वाच्यार्थः इत्युक्ते पदार्थः। अस्तु अस्तु, तर्हि वाचकः इति वदामः वा, वाचकस्य स्वीकारः अस्ति इति वदामः वा? सूत्रे यदि अस्ति तत्र कुम्भ इति वदामः तर्हि वाचकः अस्ति, वाच्यार्थः तु साक्षात् घटः अस्ति, तत् अतः तत्र कथं वक्तव्यं, तत्र वाचकः वाचकं पदं तदेव उपपदम्। अस्तु अस्तु भगिनि, तस्य यद् वाचकं पदं तदेव उपपदम् इति, तदेव तत्र मया अत्र पूर्वस्मिन् ध्येयं यत् कुम्भ इति शब्दः अपि अस्ति, कुम्भः इति अर्थः अपि अस्ति, अर्थदृष्ट्या कुम्भः वाच्यः अस्ति, कुम्भः इति शब्दः तस्य वाचकः इति स्पष्टतया तत्र दत्तमस्ति। पश्यतु, अस्य वाचकस्य उपपदसंज्ञा भवति,
अस्तु समीचीनं परन्तु अस्मिन् सूत्रे वाचकः अपि समानः अस्ति वाच्यः अपि समानः अस्ति इत्येव तत्र न वाच्यः अपि समानः अस्ति इति न न अत्र धृतिः इत्युक्ते धृतिः इति मम पुरतः कश्चन पदार्थः अस्ति इति न अत्र अर्थः नास्ति अत्र धृतिः इत्युक्ते धृतिः इति अत्र पदमेव अत्र स्वीकृतं धृतिः इति एकं पदं तस्य उपपदसंज्ञा नातः इति एकं पदं तस्य उपपदसंज्ञा धृतिः इत्यस्य अर्थः किञ्चित् भवितुम् अर्हति धृतिः इति पदस्य कः अर्थः इति अर्थः भवितुम् अर्हति इत्युक्ते तत्र पदम् अर्थः अनयोः अविनाभावसम्बन्धः पदम् अर्थः यदि पदस्य उच्चारणं भवति तदानीम् अर्थस्य ज्ञापनं भवति अस्माकं मनसि अनयोः अविनाभावसम्बन्धः अस्ति अतः एव कुम्भः इति अर्थः अपि अस्ति कुम्भ इति पदमपि अस्ति अत्र तु पदस्य एव ग्रहणं धृतिः इति पदस्य ग्रहणं नात इति पदस्य ग्रहणम् अस्तु भगिनि अस्तु अवगतं धन्यवादः तर्हि विजयलक्ष्मी भगिनी पठति वा नमस्कारः भगिनि आं भगिनि श्रूयते खलु आमाम् एतादृशसूत्रेषु यत्र उपपदसप्तमी वर्तते तत्र अस्माभिः त्रीणि कार्याणि करणीयानि भवन्ति प्रथमं तु तत्रोपपदं सप्तमी स्तम् इति सूत्रेण कर्मणि इत्यादीनां पदानाम् उपपदसंज्ञा क्रियते तत्र इति पदस्य सामर्थ्यात् एतत् ज्ञायते यत् यस्य उपपदस्य सन्निधौ यः प्रत्ययः विहितः तस्मिन् उपपदे सत्येव धातुतः अणादयः प्रत्ययाः भवन्ति न तु केवलं निर्दिष्टधातुतः यदि उपपदं न स्यात् तर्हि अणादयः प्रत्ययाः अपि न स्युः अतः कुम्भं करोति इति कुम्भकारः इत्यत्र तु समासः सिद्ध्यति किन्तु कुम्भस्य कारः इति विग्रहवाक्यं न सम्भवति यतोहि एषा उपपदसंज्ञा अण् आदि प्रत्ययविधिना सह सन्नियोगशिष्टा यतोहि एषा उपपदसंज्ञा अण् आदि प्रत्ययविधिना सह सन्नियोगशिष्टा वर्तते उपपदे सत्येव अणादयः प्रत्ययाः भवन्ति अतः एतानि उपपदानि अण् आदि प्रत्ययानां निमित्तानि कारणानि भवन्ति तदनन्तरं तैः कृत् प्रत्ययान्तैः सह उपपदस्य नित्यसमासः क्रियते ये कृत् प्रत्ययाः उपपदस्य उपस्थितौ एव धातुतः विहिताः सन्ति एवं प्रकारेण अष्टाध्याय्याः तृतीयाध्याये धात्वधिकारे यानि सूत्राणि सन्ति तेषां सर्वेषाम् अपि उदाहरणानि उपपदम् अतिङ् इति सूत्रेण विहितस्य उपपदसमासस्य उदाहरणानि भविष्यन्ति यत्र उपपदसन्निधौ एव कृत् प्रत्ययानां विधानं वर्तते पुस्तकेषु दत्तानि एकं द्वे वा उदाहरणानि तु केवलं दिक्निर्देशमात्रं केवलं मार्गसङ्केतः अतः अष्टाध्याय्याः तृतीयम् अध्यायं पठित्वा तत्र उक्तान् सर्वानपि उपपदसमासान् साधयन्तु अत्र एतादृशसूत्रेषु यत्र उपपदसप्तमी वर्तते उपपदसप्तमी इत्युक्ते सौत्रसप्तमी इति एव खलु भगिनि सूत्रे यत्र सप्तमी पदं यथा कर्मणि अण् इति सूत्रे कर्मणि इति सप्तम्यन्तपदम् अस्ति एतादृशसूत्रेषु यत्र उपपदसप्तमी भवति वर्तते
तत्र त्रीणि कार्याणि करणीयानि भवन्ति। प्रथमं तु तत्रोपपदं सप्तमीस्थम् इति सूत्रेण सप्तमी विभक्त्यां यानि पदानि सन्ति तेषां चित्वा तेषां पदानां सप्तमी अस्ति अतः उपपदसंज्ञा भवितुम् अर्हति इति निर्णयं कर्तुं शक्यते। तस्य पदस्य एव सप्तमी उपपदसंज्ञा भवति इति न, यथा अत्र कर्मणि इति पदेन यस्य पदस्य कर्मसंज्ञा भवति इति अर्थः। अतः कर्मणि इति पदस्य तु उपपदसंज्ञा न क्रियते, परन्तु कर्म इति कर्मणि इत्युक्ते सप्तम्यन्तं कर्मपदम्। अतः यस्य पदस्य कर्मसंज्ञा अस्ति तस्य पदस्य उपपदसंज्ञा क्रियते। अत्र तत्र इति पदस्य सामर्थ्यात् किं ज्ञायते चेत् यत्र उपपदसंज्ञा अस्ति, इदानीं सप्तमी पदेन निर्दिष्टः उपपदसंज्ञा अस्ति, केवलं तत्र एव यत्र उपपदम् इति वित् कान्फिडेन्स् वक्तुं शक्यते, तत्र एव धातुतः अण् आदिप्रत्ययाः भवन्ति, न तु सर्वत्र। यत्र उपपदं न भवति तत्र तु अणादिप्रत्ययाः न विधीयन्ते। अतः इदानीं कुम्भं करोति इति उदाहरणे कुम्भम् इति कर्मपदम् अस्ति। कर्मणि अण् इति सूत्रेण कुम्भम् इत्यस्य कर्मसंज्ञा अस्ति इति कृत्वा इदानीं कुम्भं करोति इति वाक्ये कृ धातुतः अण् इति प्रत्ययः विधीयते, अपि च कुम्भकारः इति नित्यसमासः भवति, उपपदसमासः इति निर्दिश्यते। अस्य समासः निर्दिष्टः भवति। अत्र ये कृत् प्रत्ययाः उपपदस्य उपस्थितौ एव धातुतः विहिताः सन्ति, तद् न अवगच्छामि भगिनी, किं वक्तुम् इच्छति भवती इति। तदनन्तरं ये कृत् प्रत्ययाः उपपदस्य उपस्थितौ एव धातुतः विहिताः सन्ति। एवं इदानीं कुम्भम् इत्यस्य उपपदसंज्ञा अस्ति, अतः तत्र कृत् इति निर्दिष्टधातुतः कृत् प्रत्यय अण् इति कृत् प्रत्ययः विधीयते, अपि च उपपदेन सह नित्यसमासः क्रियते। संयोगशिष्टः इत्यस्य अर्थः उक्तवती वा? संयोगशिष्टः इत्युक्ते संयोगशिष्टः तदेव अहं न अवगच्छामि सर्। सन्नियोगशिष्टः इत्युक्ते सः एव आगच्छति, सः एव गच्छति इत्युक्ते तेषाम् उपस्थितिः सर्वदा एवमेव भवति। यदा तत्र तुगागमः इति वयं वदामः, चेच इति तुगागमः, तत्र तुगागमः एवमेव न आयाति, तत्र चकारः परः भवेत्, तदानीमेव तुगागमः भवति। यथा अल्पप्राणचकारः महाप्राणचकारः, अनयोः सन्नियोगशिष्टः इत्युक्ते सः एव आगच्छतः, सः एव गच्छतः। व्यवधानं मास्तु इति वा? व्यवधानम् अस्तु इति न, अन्यं विहाय न तिष्ठति इत्युक्ते महाप्राणचकारः यदा अपगच्छति तदानीं तुग् अपि अपगच्छति, न तिष्ठति।
चकारः अस्ति चेदेव आयाति, चकारः नास्ति चेत् गच्छति इति इत्युक्ते क्लोज्नेस् इति वा भगिनि? सन्नियोगशिष्टः इत्युक्ते अविनाभावसम्बन्धः, वन् केनाट् एक्सिस्ट् वितौट् दि अदर्। सः एव आगच्छति, सः एव गच्छति। अस्तु अस्तु अस्तु। अत्रापि एवमेव उपपदसंज्ञा अस्ति चेदेव प्रत्ययविधानम्, उपपदसंज्ञा नास्ति चेत् प्रत्ययविधानं न भवति, केवलं प्रत्ययविधानं न भवति। अतः एव सन्नियोगशिष्टः इति वदामः। उपपदसंज्ञा प्रथमतया उपपदसंज्ञा क्रियते, उपपदसंज्ञकं पदं वर्तते चेत् तदानीं धातुतः प्रत्ययस्य विधानं भवति। उपपदसंज्ञा नास्ति चेत् प्रत्ययस्य विधानं न भवति। अस्तु अस्तु। अतः उपपदमेव तत्र निमित्तं वर्तते। उपपदनिमित्तरूपेण वर्तते चेत् तदानीं धातुतः प्रत्ययस्य विधानं भवति। निमित्तं नास्ति चेत् कार्यं न भवति। यदा प्रत्ययविधानं भवति, उपपदं वर्तते, तदानीं धातुतः प्रत्ययविधानं भवति, तदानीं समासः जायते। अतः अत्र त्रीणि कार्याणि कानि इति चेत् प्रथमतया उपपदसंज्ञायाः उपपदसंज्ञा, कस्यचित् पदस्य उपपदसंज्ञा क्रियते, तत्र उपपदं सप्तमीस्थम् इति सूत्रेण प्रथमतया उपपदसंज्ञा क्रियते, तदनन्तरम् उपपदसंज्ञकस्य पदस्य उपस्थितौ धातुतः अण् प्रत्ययः वा अन्य कोऽपि प्रत्ययः आयाति, द्वितीयं कार्यं। तृतीयं कार्यमस्ति एतेषां समासः जायते, उपपदसमासः जायते। अत्र सन्नियोगशिष्टा इत्यस्य अर्थः एव खलु ये कृत् प्रत्ययाः उपपदस्य उपस्थितौ एव धातुतः विहिताः, तदेव इति अस्ति। तदेव इत्युक्ते इदानीं कारः इति पदं कथञ्चित् अपगच्छति चेत् तत् कुम्भ इति पदमपि तत्र न भवति। सः एव आगच्छति, सः एव गच्छति। कुम्भकारः इति वयं वदामः चेत् कुम्भ इति पदमस्ति, अतः कारः इत्यपि अस्ति। अतः इदानीं कुम्भ इति नास्ति चेत् कारः अपि नास्ति। तद् इण्टर्डिपेण्डेन्स्। सम्पृक्तौ इति या वागर्थौ एव सम्पृक्तौ इति वदति खलु। आम्, अविनाभावसम्बन्धः इव अस्ति। एवं प्रकारेण अष्टाध्याय्याः तृतीयाध्याये धात्वधिकारे यानि सूत्राणि सन्ति तेषां सर्वेषामपि उदाहरणानि उपपदम् अतिङ् इति सूत्रेण विहितस्य उपपदसमासस्य उदाहरणानि भविष्यन्ति, यत्र उपपदसन्निधौ एव कृत्प्रत्ययानां विधानं वर्तते। एतत् समरी रूपेण यत् पूर्वं पठितं तस्य समरी अस्ति, तस्य संक्षिप्तरूपेण उक्तमस्ति। पुस्तकेषु दत्तानि एकं द्वे वा उदाहरणानि तु केवलं दिग्निर्देशमात्रं, मार्गसङ्केतः। अतः अष्टाध्याय्याः तृतीयम् अध्यायं पठित्वा तत्र उक्तान् सर्वान् अपि उपपदसमासान् साधयन्तु। तद् इन्स्ट्रक्षन् अस्माकं कृते इन्स्ट्रक्षन्। वयं किं कुर्मः इति चेत् समरी शीट्, एक्सेल् समरी शीट् मध्ये सर्वाणि सूत्राणि वयं स्थापयामः। स्थापयित्वा एकैकं सूत्रं स्वीकृत्य किञ्चित् पठित्वा अग्रे गच्छामः। इत्युक्ते एकस्य प्रत्येकं सूत्रस्य सम्पूर्णविवरणं न दीयते, केवलम् एकवाक्येन वाक्यद्वयेन विवरणं दीयते। तस्य इतोपि जिज्ञासा वर्तते चेत् भवन्तः स्वयं गत्वा पठित्वा अवगच्छन्तु इति मम विवक्षा। इदानीं कृदन्तपाठः भवति, तत्तु कृदन्तप्रकरणं भवति। तत् सूत्रे कुत्र सप्तमी अस्ति, कस्य सप्तमी भवति, अपि च सप्तमी भवति चेत् उपपदसंज्ञा भवति वा न वा, अपि च भवति चेत् कृत् प्रत्ययः, कस्य कृत् प्रत्ययस्य विधानं भवति, एतत् सर्वं संक्षिप्तरूपेण इदानीं पश्यामः। भगिनी, कुतः आरभ्य कियत् पर्यन्तं गन्तव्यम्? अहं पश्यामि भगिनि, तदेव अग्रे आगच्छति, प्रदर्शयामि। ओके। इत्युक्ते 3191 इति आरभ्य 34 एण्ड् 34 एण्ड् पर्यन्तं गन्तव्यं। तृतीयाध्यायस्य चतुर्थपादपर्यन्तं गन्तव्यं। बहवः बहूनि सूत्राणि सन्ति तत्र
लकारविधायकसूत्राणि अपि सन्ति, तत्र अस्माभिः न गन्तव्यं। तर्हि तान् विहाय लकारविधायकसूत्राणि त्यक्त्वा, अपि च अन्यानि अपि कृत् प्रकरणे सूत्राणि सन्ति यत्र उपपदमेव नास्ति, तत्र केवलं प्रत्ययविधानं, यथा गै प्रत्ययः, रागः, भावः इत्यादीनि पदानि सन्ति खलु, यत्र उपपदमेव नास्ति, तादृशसूत्राणि अस्माभिः त्यक्तव्यानि। अन्यानि सूत्राणि यत्र उपपदमस्ति तेषां ग्रहणम्। अतः इत्युक्ते सम्पूर्णतया अस्माभिः द्रष्टव्यं, प्रत्येकं सूत्रं गत्वा अस्माभिः द्रष्टव्यं किमस्ति उपपदं। प्रकरणं भिन्नं नास्ति, उपपदप्रकरणम् इति नास्ति भगिनि, अत्र सर्वत्र मिश्रितं वर्तते। अतः एव तत्र सङ्केतः दत्तः अस्ति खलु सूत्रे, तत्रोपदं सप्तमीस्थम् इति सूत्रं किमर्थं दत्तं? यदि उपपदप्रकरणम् इति अस्ति तदानीम् एतद् दातव्यम् इति नास्ति खलु। अतः अस्माभिः अन्वेष्टव्यं कुत्र सप्तमी विभक्तिः अस्ति, कुत्र उपपदसप्तमी इति। अस्तु, तर्हि अत्र अस्मिन् एकः संशयः पृच्छामि किं मध्ये? आमां, पृच्छतु। भगिनी, अत्र प्रथमवाक्यम् उक्तं खलु, अत्र अस्माभिः त्रीणि कार्याणि करणीयानि इति। तत्र त्रीणि कार्याणि कानि? एकं तु तत्रोपपदं सप्तमीस्थम् इति इत्यत्र सप्तमीस्थं पदं किम् इति? उपपदसंज्ञा क्रियते प्रथमतया, कस्यचित् पदस्य उपपदसंज्ञा क्रियते, तदनन्तरम् उपपदसंज्ञकपदस्य उपस्थितौ धातुतः प्रत्ययस्य विधानं, तृतीयसोपाने उपपदसमासः, समग्रस्य उपपदसमासः। तद् मया लेखनीयं त्यक्तं, विस्मृतं तत् लेखनीयं। तत्र त्रीणि कार्याणि इत्युक्तं, मम मनसि अस्ति, तत्र त्रीणि कार्याणि इत्युक्ते उपपदसंज्ञा क्रियते, उपस्थितौ धातुतः प्रत्ययः, तदानीं समग्रस्य समासः। अस्तु भगिनि, धन्यवादः। अस्तु, अत्र यद् लिखितमस्ति तत्र शोभा भगिनी वदति वा सारांशरूपेण किम् अवगतम् अत्र? आं भगिनि, तत्र एतादृशानि तत्र एतादृशसूत्रेषु त्रीणि कार्याणि करणीयानि भवन्ति इति। तर्हि प्रथमं तत्र दत्तं, तत्र उपपदं सप्तमीस्थम् इति सूत्रस्य कार्यं भवति। यतोहि तत्र कर्मणि इत्यादीनां पदानाम् उपपदसंज्ञा क्रियते। तत्र पूर्वं दृष्टं कर्मणि अण् इति सूत्रे तत्र कर्मणि इति वाचकपदस्य किं तत्र न तत्र इत्यस्य अर्थः तत्तु इत्युक्ते तत्र पूर्वं किम् अवगतम् इत्युक्ते वाचकपदस्य उपपदसंज्ञा भवति, आनुपूर्वीपदस्य इति, न तु वाच्यस्य इति। तदनन्तरं तत्र कर्मणि अण् इत्यत्र सप्तम्याः अर्थः भवति किं तत्र सप्तमी निर्देशस्य एकमात्रं प्रयोजनं तत्र उपपदम् इति ज्ञायते इति। इत्युक्ते तत्र कुम्भं कर्मणि अण् इत्यनेन तत्र द्वितीय सम्यक् अस्ति वा न वा, द्वितीय इति कर्मपदं निर्दिश्यते। कुम्भम् इति तत्र कर्मपदं भवति, तस्य उपपदसंज्ञा भवति इति पूर्वेण अभ्यासेन ज्ञातम्। इदानीं तत्र प्रथमम् उपपदसंज्ञा क्रियते, तदनन्तरं इदानीं प्रत्ययाः भवेयुः तत्र। तर्हि तत्र उपपदसंज्ञा नास्ति चेत् अणादयः प्रत्ययः न भवन्ति, तर्हि उपपदसमासः न भवति। अतः तत्र प्रथमं तु तत् कार्यं, तदनन्तरं अणादिप्रत्ययाः भवन्ति, प्रक्रिया भवति। यदि उपपदं नास्ति चेत् एते प्रत्ययाः भवितुं न अर्हन्ति। अपि च तत्र कुम्भं करोति इति कुम्भकारः इति समासः सिद्ध्यति। तत्र अग्रे किम् उक्तं,
किन्तु कुम्भस्य कारः इति तु विग्रहवाक्यं न भवति इति, यतोहि तत्र इदानीं षष्टिः आगतः, यतोहि तत्र एषा उपपदसंज्ञा अणादिप्रत्ययविधिना सह सन्नियोगनिष्ठा वर्तते। अस्तु, इदानीमेव भवत्या उक्तं तत्र सन्नियोगनिष्ठा इत्युक्ते संयोगनिष्ठा नास्ति, संयोगशिष्टा, शिष्टा, क्षम्यतां, सन्नियोगशिष्टा इत्यस्य अर्थः तत्र कोऽपि निमित्तमस्ति चेदेव अन्यत् कार्यं भवति। यथा चेचा इति उक्तवती, तत्र छकारः अपगच्छति चेत् तत्र चेचा इत्येन आगतः तुगागमः अपि अपगच्छति, तादृशः प्रसङ्गः अस्ति। यतः तत्र उपपदे सति एव। अस्तु, इदानीं तत्र एव कुम्भस्य कारः इति विग्रहवाक्यं न सम्भवति इति, कुम्भं करोति इति एव कुम्भकारः इति विग्रहवाक्यं भवति, यतोहि तत्र उपपदसंज्ञा भवति कुम्भम् इत्यस्य इति। अस्तु, तर्हि उपपदे सत्येव अणादयः प्रत्ययः भवन्ति। तर्हि एतानि उपपदानि अणादिप्रत्ययानां निमित्तानि कारणानि भवन्ति। तर्हि एतानि उपपदानि एव प्रत्ययानां निमित्तानि भवन्ति, तदेव इदानीं दृष्टवन्तः। नो चेत् एते प्रत्ययाः एव न भवन्ति, प्रक्रिया अपि न भवति, समासः न भवति। तदनन्तरं तैः कृत्प्रत्ययैः सह उपपदस्य नित्यसमासः क्रियते। तत्र नित्यसमासः कथं भवति इति इदानीं इत्युक्ते अत्र किं वक्तव्यम् इति चेत् नित्यसमासः इत्युक्ते कुम्भं करोति इति व्यस्तप्रयोगः नास्ति लोके, इति तादृशप्रयोगः नास्ति। कुम्भं करोति इति विकल्पेन कुम्भं करोति इति प्रयोगः नास्ति, अत्र समासरूपेण एव भवति, कुम्भकारः इति एव प्रयोगः। अस्तु, अतः एव नित्यसमासः। आमामाम्, इदानीम् अस्तु, आम्, नित्यसमासः इत्युक्ते तस्य विग्रहवाक्यमेव नास्ति, अविग्रहः नित्यः, अत्र नित्यसमासः अविग्रहत्वात्। आम्, धन्यवादः भगिनि। तर्हि तदनन्तरं तत्र ये कृत् प्रत्ययः उपपदस्य उपस्थितौ एव धातुतः विधाः सन्ति, तत् भवत्या उक्तं पूर्वं, इत्युक्ते तत्र उपपदस्य उपस्थितौ एव धातुतः विहिताः सन्ति इत्युक्ते तत्र पुनः अणादयः एव भवन्ति। अणादयः कोऽपि प्रत्ययः, कृदधिकार्यः कोऽपि प्रत्ययः, प्रसङ्गः अस्ति तत्र। आम्, तर्हि एवं तत्र किमस्ति, अष्टाध्याये तृतीयाध्याये धात्वधिकारे यानि सूत्राणि सन्ति तेषां सर्वेषाम् उदाहरणानि उपपदम् अतिङ् इति सूत्रेण विहितस्य उपपदसमासस्य उदाहरणानि भविष्यन्ति। उपपदम् अतिङ् इति सूत्रेण विहितस्य तेन एव उपपदसमास कर्तुं शक्नुमः इति वा, तत्र क्षम्यताम्, उपपदसमासस्य उदाहरणानि भविष्यन्ति। अस्तु, तेन तृतीयाध्याये यत्र यत्र उपपदसंज्ञा विधीयते, अपि च कृत्प्रत्ययः, कश्चन कृत्प्रत्ययः विधीयते, तत्र सर्वत्र उपपदम् अतिङ् इति सूत्रेण उपपदसमासः अपि भवति, सर्वत्र इत्युक्ते प्राधान्येन। अस्तु, अस्तु, तत्र तावत् अस्ति इति चिन्तयामि भगिनि। तत्र त्रीणि कार्याणि इत्युक्ते प्रथमं तु तत्रोपपदं सप्तमीस्थम् इत्यनेन उपपदसंज्ञा क्रियते। तदनन्तरं द्वितीयकार्यं तत्र अणादयः प्रत्ययः इदानीं भवितुम् अर्हन्ति। तदनन्तरं केवलम् एवमेव इदानीं द्वितीयकार्यम् अणादयः प्रत्ययः भवितुम् अर्हन्ति इति तावदेव वदति चेत् स्पष्टता न भवति। उपपदम् इति निमित्तं स्वीकृत्य धातुतः अणादयः प्रत्ययः भवन्ति। उपपदम् अस्तु, उपपदसंज्ञा भवति चेदेव तत्र उपपदम् इति आगच्छति। उपपदे न सति अणादयप्रत्ययः न भवन्ति, तर्हि तदेव द्वितीयकार्यं। तृतीयकार्यं तत्र समासः भवति इति, तेन किं तदनन्तरं कृत् प्रत्ययान्तैः सह उपपदस्य नित्यसमासः क्रियते इति तृतीयकार्यम्। इति सर्वत्र यत्र यत्र उपपदसमासः क्रियते तत्र सर्वत्र एकं विधायकसूत्रं भवेत्। तृतीय अध्याये
कृत् प्रत्ययस्य विधानार्थं तस्मिन्नेव सूत्रे उपपदस्य ज्ञानमपि भवति। तादृश उपपदं वर्तते चेदेव धातुतः तत्र सः कृत् प्रत्ययः विधीयते। तदानीं कृत् प्रत्ययस्य विधानानन्तरं तत्र समासः अपि जायते। उपपदम् अतिङ् इति सूत्रेण समासः जायते इति तत्र त्रीणि कार्याणि। इत्युक्ते समासविधायकसूत्रं तु द्वितीय अध्याये अस्ति, द्वितीय अध्याये द्वितीयपादे अस्ति, परन्तु कुत्र कुत्र उपपदसमासः भवति इति ज्ञातुं तृतीय अध्यायस्य ज्ञानम् अपेक्षितं। तत्र प्रथमपादात् आरभ्य चतुर्थपादपर्यन्तं तत्र ज्ञानम् अपेक्षितं। तदानीमेव कुत्र कुत्र उपपदसमासः भवति इति वयं ज्ञातुं शक्नुमः, नो चेत् न। अतः बहु सङ्घर्षः अस्ति अत्र। उपपदसमासः कुत्र भवति इति एवमेव, इत्युक्ते सामान्यतया पुस्तकेषु उदाहरणानि दीयन्ते खलु। जले जायते इति जलजः, कुम्भं करोति इति कुम्भकारः, सर्वं जानाति इति सर्वज्ञः इति एवं रीत्या उदाहरणानि दत्तानि। परन्तु तद् कथं तत्र कः प्रत्ययः विधीयते इति कथं जानीमः इति चेत् तत्सर्वं तु तृतीय अध्याये अस्ति। परन्तु समासविधानं तु एकेन सूत्रेण एव क्रियते, उपपदम् अतिङ् इति सूत्रेण। अस्तु तर्हि अस्तु अस्तु भगिनि, धन्यवादः। धन्यवादः भगिनि। हा, तर्हि इदानीं भगिनी, कुम्भकारः इत्यस्य विग्रहवाक्यं कुम्भं करोति इति न भवति इति वदति वा? कुम्भं करोति इति अस्माकम् अवगमनार्थम् एवं वयं वदामः, परन्तु वस्तुतः तत्र नित्यसमासः इति कृत्वा विग्रहवाक्यं नास्ति। अदे कुम्भस्य कारः इति विग्रहवाक्यं न सम्भवति, परन्तु कुम्भं करोति इत्यपि न सम्भवति वा? इत्युक्ते तत्र नित्यसमासः इति कृत्वा तत्र विग्रहवाक्यं नास्ति, केवलम् अस्माकम् अवगमनार्थम् एव वयं वदामः कुम्भं करोति इति वयं वदामः। उपकृष्णम् इत्युक्ते कृष्णस्य समीपम् इति एवम्। अस्तु अस्तु। इत्युक्ते सामान्यतया वयं विग्रहवाक्यं यदा वयं वदामः तदानीं विकल्पेन विग्रहवाक्येन अपि वयं वक्तुं शक्नुमः इत्येव अस्ति खलु। व्यस्तप्रयोगः अपि शक्यते इति अर्थः भवति खलु। इदानीं सीतायाः पतिः इति विग्रहवाक्यं, तदानीं समासः अस्ति सीतापतिः। अतः मम इदानीं विवक्षानुगुणम् अहं सीतायाः पतिः गच्छति इति वक्तुं शक्नोमि, अथवा सीतापतिः गच्छति इति वक्तुं शक्नोमि। तत्र विकल्पः वर्तते, परन्तु अत्र तादृशविकल्पः नास्ति। कुम्भकारः इत्येव वक्तव्यं, कुम्भं करोति इति न वक्तव्यम्। अस्तु। कश्चन कुम्भं करोति चेत् कुम्भकारः इत्येव वयं वदामः, कुम्भकारः गच्छति इत्येव वयं वदामः। कुम्भं करोति यः सः गच्छति इति न वदामः। सत्यम्। अतः नित्यसमासः। ओके, अग्रिमपरिच्छेदं वयं पठामः। अरुणा भगिनी पठति वा? आं भगिनि, नमस्कारः। कर्मणि इत्यादिषु सूत्रेषु कर्मणि इत्यादीनि सप्तम्यन्तं पदानि उपस्थितानि भवन्ति। तेषु पदेषु कुम्भ इत्यादयः वाच्यरूपेण तिष्ठन्ति। तेभ्यः पदेभ्यः कुम्भं करोति इति कुम्भकारः इत्यादीनि उदाहरणानि भवन्ति। प्रकृतसूत्रेण कुम्भम् इति शब्दस्य उपपदसंज्ञा भवति। उपपदे सति एव वक्ष्यमाणः अन् इत्यादिः प्रत्ययः स्यात्। अर्थात् कुम्भकारः इति समस्तपदे कर्मणि अन् इति सूत्रेण अन् इति प्रत्ययः तदा एव विधीयते यदा निमित्तस्वरूपेण सप्तम्यन्तपदं कर्मणि इत्यस्य वाच्यरूपेण कुम्भम् इति द्वितीयान्तं पदम् उपस्थितं भवति। कुम्भम् इति पदस्य उपपदसंज्ञा भवति। कर्मणि सूत्रे कर्मणि इति पदः सप्तम्यन्तं पदमस्ति उपस्थितम् अस्ति। सप्तम्यन्तं पदमस्ति। तेषु
पदेषु कुम्भ इत्यादयः वाच्यरूपेण तिष्ठन्ति कर्मणि पदे किमर्थम् अत्र कर्मणि अत्र कुम्भ कुत्रमस्ति भगिनि तेषु पदेषु कुम्भ न इति कर्मणि इति वयं वदामः चेत् कर्मणि इत्यस्य अर्थः प्रथमार्थे वयं स्वीकुर्मः कर्म इति अर्थः कर्म इत्युक्ते कर्मपदम् इति अर्थः कर्मपदम् इत्युक्ते तर्हि अस्माकं विवक्षानुगुणं कर्मपदानि भिन्नानि भवन्ति इदानीं नगरं करोति इति नगरकारः इत्यपि अहं वक्तुं शक्नोमि अतः कर्म इत्यनेन केवलं कर्म इति पदम् उपपदरूपेण भवति इति न अर्थः अत्र साक्षात् यत् पदं दत्तमस्ति सूत्रे कर्म इति पदं ककारः अकारः रेपः मकारः अकारः इति तद् पदं नास्ति अत्र कर्म इत्यनेन कर्मसंज्ञकम् अस्ति तर्हि यस्य कस्यापि कर्मसंज्ञा भवति तादृशपदम् अत्र वाचकरूपेण यदा विद्यते तदानीं कृ धातुतः अण् प्रत्ययस्य विधानं भवति प्रकृतसूत्रे कुम्भम् इति शब्दस्य उपपदसंज्ञा भवति उपपदे अस्ति एव अन् इत्यादि प्रत्ययः कर्तुं शक्यते अर्थात् कुम्भकारः इति समस्तपदे कर्मणि अन् इति सूत्रेण अन् इति प्रत्ययः तदा एव विधीयते तदा निमित्तस्वरूपेण सप्तम्यन्तं पदम् ओके अत्र सूत्रं वदति कर्मणि एकस्य पदं सप्तम्यन्तम् अस्ति चेत् उपपदसंज्ञा भवति उपपदं कर्म इति चेत् वाच्यरूपेण कर्मशब्दः अत्र कुम्भम् इति भवति उपपदसंज्ञा कुम्भम् इति उपपदसंज्ञा भवति तदनन्तरं कर्मणि इति सप्तम्यन्तपदम् अस्ति कारणात् कृ धातुतः अन् प्रत्ययः विधीयते सप्तमीस्थम् सूत्रेण ततः तदेव भगिनि आमां समीचीनं भगिनि इति तदेव इत्युक्ते अत्र कर्मणि द्वितीया इति सूत्रमस्ति खलु कर्मणि द्वितीया इत्यनेन यस्य कर्मसंज्ञा भवति तस्य द्वितीया विभक्तिः भवति अतः अत्र कर्म इत्यनेन यस्य कर्मसंज्ञा वर्तते अपि च तस्य द्वितीया अपि भवति अतः द्वितीयान्तं पदं यस्य कर्मसंज्ञा वर्तते इति तादृशपदस्य उपपदसंज्ञा भवति इति अर्थः आयाति अत्र कर्म इत्युक्ते कर्मपदम् इति अर्थः यस्य कर्मपदं भवति तादृशकर्मपदस्य द्वितीयविभक्तिः अपि भवति तर्हि तादृशपदस्य उपपदसंज्ञा भवति तादृशपदं निमित्तरूपेण वर्तते चेत् धातुतः अण् प्रत्ययः भवति इत्युक्ते पूर्वस्मिन् परिच्छेदे यद् उक्तं तदेव तस्य पुनरुक्तिः अस्ति केवलं स्पष्टीकरणार्थं तावदेव अस्तु धन्यवादः समीचीनं तर्हि इदानीं किञ्चित् अग्रे गच्छामः तत्र किं सुभदा भगिनी पठति वा भगिनी क्षम्यतां भगिनी कर्मण्यन् इति सूत्रं यदा वदामः तस्य अर्थः एतादृशं स्यात् यत् कर्मणि उपपदे सति अन् प्रत्ययः विधीयते इति वक्तुं शक्नुमः वा इति एव कर्मणि उपपदे सति धातुतः अण् प्रत्ययः भवति तर्हि अत्र उपपद इत्यस्य अर्थः तत्र उपपदं सप्तमीस्थम् इत्यस्मात् स्वीकर्तव्यम् अपि च तत्रैव कर्मणि यत्र भवति कर्मसंज्ञा यत्र भवति सप्तमीरूपेण कर्म सूत्रेषु सप्तमी स्यात् किन्तु उदाहरणेषु कर्मसंज्ञा यस्य अस्ति तस्मात् अण् प्रत्ययः धातुतः विधीयते इति अर्थः द्वयोः सूत्रयोः प्रयोगः एकत्र स्यात् आमां संज्ञाविधायकसूत्रस्य प्रयोगः सर्वत्र भवति अनेन सूत्रेण विधानं प्रत्ययविधानं भवति भगिनी कोऽपि पदं कर्मपदं भवेत् कुम्भ एव
स्वीकृतम् अस्ति इत्युक्ते अत्र सर्वत्र कृतधिकारे सर्वत्र शिष्टप्रयोगः अस्ति चेदेव वयं कर्तुं शक्नुमः तत्र किमपि कर्मपदम् अस्ति इदानीं किमस्ति अन्नं करोति इति अन्नकारः इति एतादृशप्रयोगः लोके अस्ति वा इति द्रष्टव्यम् अन्नकारः इति पदम् अस्ति वा लोके धातुः अपि केवलं कृ एव भवेत् तदर्थमेव अहं वदामि तत्र कृ एव भवेत् वा अन्यत् भवितुम् अर्हति वा इति सर्वं शिष्टप्रयोगः इत्युक्ते साहित्येषु कुत्रचित् अस्ति वा इति अत्र सामान्यतया उदाहरणानि कथं भवन्ति चेत् कुम्भकारः शास्त्रज्ञः इति भवति खलु शास्त्रं जानाति तद्भिन्नं शास्त्रं जानाति तत्र तु अण् प्रत्ययः न भवति अत्र कर्मणि अण् इत्यत्र उदाहरणानि कानि इति चेत् न कुम्भं करोति कुम्भकारः नगरं करोति नगरकारः काण्डं लुनाति इति काण्डलावः शरलावः इति तत्र कतिचन उदाहरणानि सन्ति इतोपि उदाहरणानि भवितुम् अर्हन्ति अस्मिन् क्षेत्रे साहित्यादिषु इत्युक्ते समासस्य प्रसङ्गे सर्वत्र एवमेव खलु शिष्टप्रयोगः अस्ति चेदेव अस्माभिः तादृशप्रयोगः करणीयः इत्युक्ते मया यद् उक्तं तद् अन्यैः बुध्यते वा न वा इति एका वार्ता खलु अनन्तरं एतादृशप्रयोगः लोके अस्ति वा इति अन्या वार्ता यद् अहं वदामि तद् भवत्या अवगम्यते परन्तु तादृशपदं लोके नास्ति इदानीम् अहं वदामि अन्नं करोति इति अन्नकारः इति अहं वदामि एतादृशपदम् अस्ति वा न वा इति न जाने कोशेषु अस्ति वा इति द्रष्टव्यं परन्तु अन्नकारः इति अहं वदामि चेत् भवती अवगच्छति खलु अन्नं करोति इति भवती अवगच्छति परन्तु तादृशप्रयोगः अस्ति वा लोके इति द्रष्टव्यं तादृशप्रयोगः नास्ति चेत् अस्माभिः कर्तुं न शक्यते भगिनी एकः पुरुषकारः इति पदं मया दृष्टं पुरुषकारः नाम यत्नः इति अर्थे तर्हि तस्य अपि उपपदसंज्ञा भवति वा अत्र पुरुषकारः इति तत्र न कः प्रत्ययः विहितः अस्ति कारः इति शब्दः अस्ति घञ् प्रत्ययः इति उक्तमस्ति घञ् प्रत्ययः इत्युक्ते तत्र भिन्नसूत्रेण भवेत् भिन्नसूत्रेण भवति तत्र उपपद वर्तते तत्र भिन्नसूत्रेण कार इति शब्दः निष्पन्नः घञ् प्रत्ययेन अतः पुरुषं करोति इति पुरुषकारः इति अत्र न वक्तव्यम् अत्र तत्र पुरुषस्य कृतिः करणे इति दत्तमस्ति कोशे पुरुषस्य कृतिः नाम यत्नः एफर्ट्स् इति अर्थे अधिकारः इत्यपि अस्ति एकं सुभाषितमस्ति ते तस्मिन् पठितवती ह्यः पुरुषकारः इति अस्तु पठामि वा भगिनी अग्रे आमां कृपया पठतु आम् एतादृशेषु किन्तु कुम्भयोगः अम् इत्यत्र वा अग्रिमं वा कुम्भयोगः अम् इत्यत्र एव कुम्भयोगः अम् इत्यस्य उपपदसंज्ञा भवति इति कारणेन कर्मण्यण् इत्यनेन सूत्रेण अण् इति प्रत्ययस्य विधानं भवति यद्यपि प्रकृतसूत्रे तत्र इति पदं विना अपि धातोः इत्यस्य अधिकारः वर्तते इति कृत्वा धात्वाधिकारे अर्थः स्वतः लभ्यः अस्ति तथापि तत्र इति पदस्य ग्रहणं कृतम् अस्य तात्पर्यम् अस्ति यत् तस्मिन् धात्वधिकारे सूत्रेषु यत्र सप्तम्यन्तपदानि सन्ति तत्र सूत्रविहितं कार्यम् उपपदसंज्ञायाः अनन्तरम् एव भवति यदि एतादृशः अर्थः न स्वीक्रियते तर्हि कर्मण्यण् इति सूत्रस्य अर्थः एवं भवति यत् कर्मार्थे अण् इति प्रत्ययः विधीयते इति परन्तु एतादृशः अर्थः अनिष्टः वर्तते एतादृशेन अनिष्टार्थेन केवलं धातुमात्रात् अण् इति प्रत्ययः विहितः अभविष्यत् येन कारः इति प्रयोगः अभविष्यत्
प्रकृतसूत्रे तत्र इति पदस्य ग्रहणेन उपपदम् अस्ति चेदेव प्रत्ययः विधीयते इति अर्थः आयाति। अग्रिममपि पठामि वा भगिनी? तत्र इत्यस्य एव विवरणं भवति तत्रापि। तत्र इति पदं साकाङ्क्षं, पठतु पठतु। तत्र इति पदं साकाङ्क्षं वर्तते, अतः तस्य पूर्तिः धातोः इत्यस्य आधारिकानुवृत्त्या एव भवति। धात्वधिकारे यद्यपि सूत्रद्वयं वर्तते, धातोरेकाचो हलादे क्रिया समभिहारे यं धातोः च, तथापि समीपस्थं सूत्रं धातोः इति एव ग्राह्यम्। अतः धातोः इति सूत्रस्य अधिकारे किञ्चित् सूत्रं न आयाति चेत् तस्मिन् सूत्रे उपपदसंज्ञायाः प्रवृत्तिः न भवति। अस्तु, अत्र कुम्भम् इति कुम्भयोगः अम् इति अस्ति। कुम्भम् इति पदं कर्मत्वेन तत्र उपयुज्यते, अतः कर्मण्यण् इति सूत्रं तत्र प्रवृत्तं भवति। कुम्भयोगः अम् अत्र इत्यस्य उपपदसंज्ञा भवति, तर्हि तदा एव कर्मण्यण् इति सूत्रेण धातुतः अण् इति प्रत्ययस्य विधानं भवति। तत्र एका शङ्का क्रियते यत् धातोः इत्यस्य अधिकारः किमर्थमस्ति। यद्यपि धातोः इत्यस्य अधिकारः न वर्तते, तथापि धात्वधिकारे अर्थः स्वतः लभ्यः अस्ति, अतः तथापि तत्र इत्यस्य ग्रहणं कृतमस्ति। अस्तु, तर्हि कर्मण्यन् इति धातोः इति धात्वधिकारे भवति। धातोः इति 3191 इति अस्ति, तस्मिन् अधिकारे एव कर्मण्यन् इति सूत्रमपि आयाति। तर्हि तत्रैव धातोः इत्यस्य अधिकारे भवति इति कृत्वा धात्वधिकारः तत्र भवति एव, तर्हि पुनः तत्र इत्यस्य ग्रहणं किमर्थम् इति अत्र शङ्का उदेति। तर्हि ते वदन्ति यत् अस्य तात्पर्यमस्ति यत् तस्मिन् धात्वधिकारे सूत्रेषु यत्र सप्तम्यन्तपदानि सन्ति, तर्हि केवलं धातोः इत्यनेन कर्मण्यन् इति सूत्रं तस्य अधिकारे आयाति इति कृत्वा अग्रे गच्छामः चेत् तत्र केवलं तस्य अर्थः भवति यत् केवलं धातुमात्रात् अण् इति प्रत्ययः विहितः भवति, येन कारः इति तत्र तस्य रूपसिद्धिः भवेत्। कृयोगः अण्कारः इति तत्र अन्यत् किमपि निमित्तस्य अन्यस्य कस्यापि निमित्तस्य अपेक्षा न भवति इति तस्य अर्थः भवति। परन्तु यदा तत्र इति उपयुज्यते सूत्रे, तर्हि तेन ज्ञापनं भवति अथवा तेन निर्दिष्टं भवति यत् यदा कदापि उपपदसंज्ञा भवति, सप्तम्यन्तं पदं सूत्रेषु सप्तम्यन्तं पदमस्ति, तथा उपपदसंज्ञायाः अपि तत्र विधानं भवति, तदा एव धातुतः अण् इति प्रत्ययः भवेत् इति तस्य अर्थः भवति। यदा केवलं धातोः इति आधारीकृत्य यदा कर्मण्यण्णति भवति चेत् कुत्रापि कारः इति भवेत्, परन्तु तत्र उपपदसंज्ञायाः अपेक्षा नास्ति। परन्तु तत्तु न इष्टम्। अत्र तु उपपदसंज्ञा भवेत्, तस्मात् अनन्तरमेव धातुतः अण् वा कोऽपि कृत् प्रत्ययः भवेत् इति अर्थे तत्र इति पदस्य सूत्रे विधानमस्ति। अपि च तत्र इति पदं साकाङ्क्षं वर्तते इति अपि दत्तमस्ति। अतः तस्य पूर्तिः धातोः इत्यस्य आधारिक अनुवृत्त्या एव भवति। तत्र इति पदं तत्र नाम कुत्र इति एका शङ्का उदेति। तत्र नाम केवलं तत्र इत्यनेन किमपि न ज्ञायते, तर्हि तत्र इति वदनेन कुत्र इति एका आकाङ्क्षा भवति। तर्हि धातोः इत्यस्य इति आधारीकृत्य एव तत्र इति पदं भवति। अतः तस्य आकाङ्क्षायाः पूर्तिः तु धातोः इति आधारिक अनुवृत्त्या भवति, यतोहि धातोः इत्यस्य अधिकारः अनुवृत्तिरूपेण तस्मिन् आयाति। अतः धातोः इति आधारीकृत्य एव भवति। अतः तत्र नाम धातोः इति एव अर्थः।
परन्तु तत्र अन्यः एकः बिन्दुः अस्ति यत् तत्र उपपदसंज्ञा अपि भवेत् इति। तर्हि धात्वधिकारे सूत्रद्वयं वर्तते, धातोरेकाचो हलादे क्रिया समभिहारे यम् अपि च धातोः। तस्मात् केवलं धातोः इत्यस्य चयनं किमर्थम् इति चेत् धातोः इति समीपस्थं सूत्रमस्ति 3191 इति। तस्मात् अनन्तरं तत्र उपपदं सप्तमीस्थम् इति सूत्रं तस्मात् समीपमस्ति, तस्य समीपमस्ति। अतः धातोः इति सूत्रस्य अधिकारे किञ्चित् सूत्रं न आयाति चेत् तस्मिन् सूत्रे उपपदसंज्ञायाः प्रवृत्तिः न भवति। तर्हि यथा भवती उक्तवती तत्र सन्नियोगशिष्टः अत्र प्रयोगः भवति, यदा उपपदसंज्ञा भवति तदा एव तत्र धातोः इत्यस्य अधिकारे कृत् प्रत्ययः भूत्वा तस्मात् अनन्तरम् उपपदसंज्ञा भवति इति कानिचन सोपानानि एव सन्ति। तथैव कार्यं भवेत् इति कृत्वा तत्र इति पदस्य निर्देशः सूत्रे अस्ति। तावदेव भगिनि। समीचीनं भगिनि, सम्यक्तया उक्तवती, समीचीनं। तर्हि इदानीं किं प्रश्नः वा? प्रश्नः अस्ति भगिनि, पृच्छतु। भगिनि, इदानीं कुम्भकारः इति पदमस्ति, वयं जानीमः तत्र उपपदसमासः अस्ति इति। अत्र कुम्भं करोति इति विग्रहवाक्यः च, तर्हि तत्र कारः इत्यस्य भावः कुत्र अस्ति? इदानीं वयं तदपि जानीमः कृधातुतः अन् प्रत्ययः विधीयते इति, किन्तु विग्रहवाक्ये वयं कुम्भं करोति इति एव वदामः। तर्हि अत्र कारः इति कुत्र, केवलं समासे एव कारः इत्यस्य भावः? आमाम्, इत्युक्ते सामान्यतया लोके तथा एव वयं वदामः, यत्र विग्रहवाक्ये तिङन्तपदं वर्तते तद् उपपदसमासः इति सामान्यबोधः अस्ति खलु सर्वेषां। तर्हि करोति इत्यत्र कृधातुः वर्तते, अतः कृधातुः अत्र कारः इति। अपि च कुम्भम् इत्यस्य किम् अत्र कर्मसंज्ञा अस्ति, विग्रहवाक्ये कुम्भम् इति कर्मसंज्ञा अस्ति इति कारणात् कर्मण्यन् इत्यनेन तस्य धातुतः ततः परं विद्यमानस्य धातुतः अन् प्रत्ययः अपि विधीयते इति च। आम्, विग्रहवाक्ये कुम्भम् इति अस्ति। कुम्भम्, आमाम्, इत्युक्ते अत्र अश्वपदविग्रहवाक्यम् इति वयं वदामः, यद्यपि अश्वपदविग्रहवाक्यम् इति वयं वदामः, यतोहि कुम्भं करोति इति वदति, यथा भवती वदति कुम्भम् इति शब्दः तु वर्तते, परन्तु कारः इति पदं तु विग्रहवाक्ये नास्ति, अतः अश्वपदविग्रहवाक्यम् इति वयं वदामः। परन्तु तत्र विकल्पेन अश्वपदविग्रहवाक्यमपि भवति इति न, विकल्पेन व्यस्तप्रयोगः अपि भवति इति नास्ति, तत्र नित्यसमासः अस्ति, तावदेव। नो चेत् तत्र अलौकिकविग्रहवाक्यं यदा कुर्मः तत्र प्रायः तत्र कुम्भम् इति एव अस्ति खलु, तत्र तदग्रे पश्यामः, तदग्रे आयास्यति, तत्र अम् एव भवति वा किमपि अन्यत् भवति वा, अन्यत् भवति वा इति। अस्तु अस्तु, अत्र अश्वपदविग्रहवाक्यम् इति वयं वक्तुं शक्नुमः कुम्भं करोति इति, परन्तु व्यस्तप्रयोगः न शक्यते, तावदेव। नित्यसमासः इत्युक्ते व्यस्तप्रयोगः नास्ति, अवगमनार्थं, केवलम् अवगमनार्थं कुम्भं करोति इति वयं वदामः। अस्तु अस्तु। इदानीम् अन्धकारः इति शब्दः अस्ति खलु, अन्धकारः, अन्धं करोति इति अन्धकारः इति, तत्रापि समासः उपपदसमासः वर्तते। तत्र अस्माकं बोधः अस्ति वा अन्धकारः इति? अन्धकारः इति शब्दस्य प्रयोगः बहुधा भवति, परन्तु तत्रापि उपपदसमासः अस्ति, अन्धं करोति इति अन्धकारः। अपि च भगिन्या उक्तं जले जातः इति जलजा इति उक्तवती खलु, किन्तु तत्तु कर्मण्यन् इत्यनेन नास्ति, अन्येन भिन्नसूत्रेण उपपदसंज्ञा भवति वा तत्र? आमाम्, अवश्यम्। अस्तु, अवश्यम् इति सर्वत्र एवमेव भिन्नभिन्नसूत्रैः कार्यं भवति। सामान्यतया वयं सर्वेषां बोधः एकत्र कुर्मः, उपपदसमासस्य एतानि उदाहरणानि इति उक्त्वा वयं सर्वाणि वयं पठामः, परन्तु तत्सर्वम् अपि एकेन सूत्रेण एव प्रत्ययस्य विधानं भवति इति न, तत्र भिन्नभिन्नसूत्राणि सन्ति।
अस्तु भगिनि। अस्तु, तर्हि इदानीम् अत्र कः भवतेव वदतु एकवारम् अत्र सारांशः कः इति। लक्ष्मी भगिनी। अत्र उक्तं यत् कर्मण्यण् इति सूत्रेण अण् प्रत्ययस्य विधानं भवति। तत्र इति पदेन धात्वधिकारः निर्दिष्टः अस्ति, अपि च उपपदसंज्ञकः यत्र वर्तते इत्यपि अर्थः स्यात्। यदा उपपदसंज्ञः वर्तते, यदा धातोः अधिकारः यदा वर्तते, तदा एव धातुतः उपपदसंज्ञकात् अनन्तरं यः धातुः अस्ति तस्मात् अण् प्रत्ययः विधीयते इति कर्मण्यण् इत्यस्य अर्थः स्यात् इति एव सारांशः वा, अन्यत् किमपि अस्ति वा? अपि च कारः इत्यस्य अपि उक्तं। कारः इति यत् किम् अण् प्रत्ययस्य विधानेन एव कृ धातुतः कारः इति पदं निष्पद्यते, तेनैव कुम्भकारः कुम्भम् इति अस्ति, परं कृ धातुतः अण् प्रत्ययस्य विधानेन कारः इति प्रयोगः अपि भूत्वा कुम्भकारः इति प्रयोगः। केवलं सारांशः उक्तवती, तदेव इति भावयामि। आमाम् इति तत्र इति पदं वस्तुतः अनावश्यकं, तथापि अस्ति केवलं सतिसप्तम्याः प्रयोगस्य बोधनार्थं। तादृश उपपदं वर्तते चेत् एव उपपदे सत्येव धातुतः प्रत्ययस्य विधानम् इति अर्थः अस्ति। तद् धातोः अधिकारः तु तृतीय अध्यायस्य प्रथमपादे 91तमं सूत्रं वर्तते, धातोः इत्यस्य अधिकारः। ओके, अस्तु, समीचीनं। तर्हि इदानीम् अग्रे गच्छामः। तर्हि वंशी भगिनी पठति वा? कुम्भं करोति इति कुम्भकारः। अत्र कर्म कुम्भम् इति उपपदे सति कर्मण्यन् इति सूत्रेण कृ धातुतः अन् इति कृत् प्रत्ययः प्राप्तः भवति। उपपदसंज्ञा अणादिप्रत्ययविधिना सह सन्नियोगशिष्टा वर्तते, अतः अण् प्रत्ययस्य प्रवृत्त्या सह एव उपपदम् अतिङ् इति सूत्रेण समासः अपि प्राप्यते। कुम्भं करोति इति तु केवलम् अर्थप्रदर्शनमात्रम् अस्ति, न तु विग्रहं वाक्यम्, यतोहि नित्यसमासानां स्वपदैः विग्रहः न भवति। अस्तु, कुम्भकारः इत्यस्मिन् उदाहरणे कुम्भं करोति इति पदद्वयं यदा द्वयोः समासः भवति उपपदम् अतिङ् इति सूत्रेण कुम्भकारः इति निष्पन्नं भवति। तत्र कर्मवाच्यं पदमस्ति कुम्भ इति पदमस्ति, अतः तत्र उपपदसंज्ञा प्राप्नोति। उपपदसंज्ञा यदा प्राप्नोति तस्मात् धातुतः कृ धातुतः अण् प्रत्ययस्य विधानं भवति। कृत् प्रत्ययः अस्ति, अण् इति कृत् प्रत्ययः अस्ति, तस्य विधानं भवति। यदा उपपदसंज्ञा अस्ति तस्मादेव धातुतः विशिष्टप्रत्ययाः प्रत्ययानां विधानं भवति इति अपि अस्ति, यतोहि तत्र उपपदसंज्ञां विना तत्र तु धातुतः विशिष्टप्रत्ययाः योजनं न भवति इति अपि अस्ति। उपपदसंज्ञा अणादिप्रत्ययविधानः, तत्र सन्नियोगशिष्टा इति शब्दः प्रयुक्तः अस्ति। तत्र सन्नियोगशिष्टा इत्यनेन तत्र यदा उपपदसंज्ञा समासे पूर्वपदं भवति तस्मादेव धातुतः तत्र कृत् प्रत्ययस्य विधानं भवति इति अस्य शब्दस्य अर्थः अस्ति। अपि च तत्र समासः उपपदमतिम् इति सूत्रेण समासः भवति। कर्मणि यन् इत्यनेन उपपदसंज्ञा प्राप्नोति। कर्मपदं यत् समासे अस्ति तत्र उपपदसंज्ञा न प्राप्नोति, कर्मणि यणि सूत्रेण प्रत्ययविधानं भवति। उपपदे सत्येव प्रत्ययविधानं, उपपदसंज्ञा तु तत्र उपपदं सप्तमी, क्षम्यतां, कर्मणि यन् इति अन् विधानं भवति, क्षम्यतां, तत्रोपपदं सप्तमी स्थम् इत्यनेन तत्र उपपदसंज्ञा प्राप्नोति। कर्मपदं यत् समासे अस्ति तत्र तस्य उपपदसंज्ञा भवति।
कुम्भं करोति इति तत्र विग्रहवाक्यं नास्ति, केवलम् अर्थप्रदर्शनार्थमेव अस्ति, यतोहि तत्र नित्यसमासः अस्ति इति कारणात् अश्वपद अश्वपदविग्रहः भवति, यतोहि तत्र स्वपदैः विग्रहवाक्यं न प्रयुक्तः शक्यते इति कारणात् अश्वपदविग्रहवाक्यं भवति। अतः अर्थप्रदर्शनार्थम् एव कुम्भं करोति इति कुम्भकारस्य इत्यस्य समासस्य विग्रहवाक्यं न वदामि, परन्तु अर्थप्रदर्शनार्थमेव वक्तुं शक्नुमः इति अपि अस्ति तत्र। समीचीनं भगिनि, धन्यवादः, सम्यक् अस्ति। तर्हि उमा भगिनी सारांशरूपेण वदति वा किम् उक्तम् अत्र? नमस्कारः। नमस्कारः। कुम्भं करोति इति कुम्भकारः एव प्रायेण वयं वदामः। कर्मण्यन् इति सूत्रेण कृ धातोः स्थित अन् प्रत्ययः कृत् प्रत्ययः योजयति। उपपदसंज्ञा तस्मात् उपपदसंज्ञा विधीयते। उपपदसंज्ञा वर्तते चेदेव प्रत्ययविधानम्। उपपदम् अति इति सूत्रेण समासः प्राप्यते। कुम्भं करोति हस्तप्रदर्शनेन वयं वदामः कुम्भं करोति इति कुम्भकारः। विग्रहवाक्यं न भवति, केवलम् अर्थबोधनार्थं। केवलम् अर्थबोधनार्थं विग्रहवाक्यं न वर्तते। नित्यसमासानां स्वपदैः विग्रहः न भवति। केवलम् अश्वपदविग्रहः अस्ति अत्र। अश्वपदविग्रहः अस्ति। अस्तु, समीचीनं भगिनि, धन्यवादः। सरला भगिनी अग्रे। कृ धातुत अण् प्रत्यय सति कर्तृकर्मणोः कृति इति सूत्रेण अनुक्ते कर्मणि षष्ठी विभक्ति भवति, न तु द्वितीया। अतः विग्रहे अम् इति न लेखनीयम्, अपि तु ङस् इति प्रयोक्तव्यम्। कुम्भ योग ङस् योग कृ योग अण्, एतत् एव अत्र अलौकिकप्रख्यावाक्यं वर्तते। लोके प्रयोग अनर्थत्वम् एव अलौकिकत्वम् अनर्हत्वम् लोके प्रयोग अनर्हत्वम् एव अलौकिकत्वम् इति उच्यते। ततः अचोन्यनति इति सूत्रेण अन्त्य अचः स्थाने वृद्धौ कृतायां कुम्भयोगङस् योगकार इति रूपं भवति। अत्र उत्तरपदं कार इति इदानीं सुबन्तं नास्ति। सुप्रत्ययस्य अभावात् एतत् केवलं कृदन्तप्रातिपदिकम् एव वर्तते। अस्याम् एव अवस्थायाम् उपपदं मतिङ् इति सूत्रेण समासः जायते। समासत्वात् प्रातिपदिकसंज्ञायां सत्यां सुपो धातु प्रातिपदिकयो इति सुप्लुकी कृते कुम्भकार इति समासः सिद्ध्यति। लिङ्गवचनं विभक्त्यः तु तदनन्तरं प्रवर्तन्ते। इदानीं प्रक्रिया दत्तम् अस्ति। कुम्भं करोति या कर्मणि आणते सूत्रेण यदा अण् प्रत्यय विधीयते ततो सप्तमी सम् अनेन यदि कर्मपदस्य उपपदसंज्ञा भवति, कर्मणि अनेन अण् प्रत्यय विधीयते, तदनन्तरम् उपपदमतिङ् अनेन यदि समासः भवति तो कथं प्रक्रिया आगच्छति तो इति अस्ति। त्रिधातुत अण् प्रत्यय विधीयते यदा वयं जानीमः कुम्भं योग कृ योग अण् इति अस्ति।
तो क्रि इति धातु च अण् प्रत्यय गच्छति कर्मणि अनेन सूत्रेण। तो किन्तु सूत्रमस्ति कर्तृकर्मणो कृति यत् वयं षष्ठी तत्पुरुषसमासे दृष्टवन्तः। तत्र यत् अनुक्तं कर्म अस्ति तस्य षष्ठी विभक्ति भवति न तु द्वितीया। तो इदानीं कुम्भं करोति अत्र इति अनुक्तम् अस्ति कुम्भं, तो तत्र षष्ठी विभक्ति भवेत्। तो इति अम् न कुम्भयोग अम् इति न लेखितुं शक्नुमः कर्तृकर्मणो कृति, अनेन षष्ठी विभक्ति दातव्यं। तो अलौकिकविग्रहवाक्य भवति कुम्भयोग ङस् योग क्रि योग अण्। तो एतत् एव अलौकिकवाक्यमस्ति। तदनन्तरं अचोञ्जनति इति वयं जानीमः। जनित् परे धातुतः वृद्धि भवति, तो कृ इत्यस्य वृद्धि भवति, अण् इति नित् अस्ति। तो अत्र कुम्भयोग ङस् योगकार कृ इति वृद्धिभूत कार भवति, कार योग अण् इत्यस्य एव अवशिष्यते, तो कार इति भवति। इदानीं कुम्भयोग ङस् योग कार इति आगच्छति। उत्तरपदं कार इति इदानीं सुबन्तं नास्ति। तो अस्माकम् अपि द्वितीय उपपदमतिङ् अत्र यत् निमित्तम् अस्ति उपपदे सति कृदन्त प्रातिपदिकस्य विधानं भवेत्, न तु सुबन्तपदस्य इति वयम् इति परिभाषा दृष्टवन्तः। तो तत्र इदानीं कार् यत् पदमस्ति तत्र सुबन्तं पदं विहितं नास्ति इदानीं। तो अत्र निमित्तम् अपि उपपदमतिङ् इति प्रातिपदिक इत्यस्य पूर्ति भवति। तो सुप्रत्ययस्य अभावात् इति आगच्छति कुम्भयोग ङस् योगकार। तो समासत्वात् प्रातिपदिकसंज्ञा सत्यं सुपो धातु प्रातिपदिकयोः, अनेन ङस् इत्यस्य लोप भवति। तो कुम्भयोगकार तो कुम्भकार इति सिद्ध्यति। तदनन्तरं वयं जानीमः लिङ्गवचनं यत् अस्माकं विवक्षा अस्ति तत् अनुगुणं लिङ्ग वचनस्य प्रत्ययः विधीयते। आं समीचीनं भगिनि, धन्यवादः। अत्र कोऽपि प्रश्नः अस्ति वा? कर्तृकर्मणो कृते अत्र अलौकिकप्रक्रियायाम् एवम् अत्र अम् इत्यस्य स्थाने नस् इति भवति। यद्यपि अत्र अश्वपदविग्रहे कुम्भं करोति इति तत्र तु द्वितीया एव अस्ति, कुम्भम् इति द्वितीया एव अस्ति, परन्तु प्रक्रियायां कृद्योगे षष्ठी भवति इति कृत्वा कृद्योगे कर्तुः कर्मणः षष्ठी इति कृत्वा अत्र कर्मणः षष्ठी। अतः कुम्भयोगः नस् योगः कृयोगः अण् इत्येव भवति अलौकिकविग्रहः। भगिनी, यदि कोऽपि न स्मरति कर्तृकर्मणो कृति इति कर्तव्यं, कुम्भयोग अमपि यदि लिखति तथापि सुपो धातु प्रातिपदिकस्य लोपः भवति, तो किमपि हानि न तथा नास्ति। इत्युक्ते मेकानिकलि भवती कर्तुम् इच्छति चेत् हानिः नास्ति इति भवती वदति। यतोहि सुप्रत्ययस्य लोपः एव भवति, अतः यत्किमपि भवतु, षष्ठी भवतु, पञ्चमी भवतु, यत्किमपि भवतु इति नास्ति अत्र। इत्युक्ते तत्र शास्त्रीयरीत्या अस्माभिः वक्तव्यं खलु, शास्त्रीयरीत्या सम्यक्तया वक्तव्यम्। अम्मि इति वदति चेत् तत्र कृद्योगे षष्ठी भवेत् इति अस्ति खलु, अतः विग्रहवाक्ये कुम्भं करोति इत्यत्र तु तत्र कृदन्तं नास्ति इति कृत्वा तत्र षष्ठी नास्ति, कुम्भम् इति द्वितीया भवितुम् अर्हति, यतोहि कुम्भम् इति करोति इत्यस्य कर्मपदमस्ति। परन्तु अलौकिकविग्रहवाक्ये यदा वयं कृयोगः अण् इति वयं वदामः तदानीं तत्र कृदन्तं वर्तते तत्र कृयोगः अम् इति वदति चेत् तर्हि व्याकरणं न जानाति इति कोऽपि चिन्तयेत् खलु। कृद्योगे कर्तुः कर्मणः षष्ठी, अतः तत्र नस् इत्येव वक्तव्यं, यद्यपि तत्र प्रत्ययस्य लोपः भवति तथापि। यतोहि एतत् सर्वं शास्त्रीयचिन्तनं खलु। लोके तु कृयोगः कुम्भयोगः नस् योगः कृयोगः अण् इति कोऽपि न वदति, तर्हि शास्त्रीयरीत्या वक्तव्यं। तर्हि यः शास्त्रं जानाति तस्य कृते समीचीनं न भवति, दोषः भवति। परन्तु यद् भवती वदति तद् अवगच्छामि, मेकानिकलि सत्यं, प्रत्ययस्य लोपः एव भवति, अतः यत्किमपि भवतु कः क्लेशः इति।
तर्हि वस्तुतः कुम्भकारः इति वदामः चेत् कुम्भम् इत्यस्य कर्मसंज्ञा अश्वपदविग्रहवाक्ये दृश्यते, अपि च कारः इत्यस्य अण्प्रत्ययस्य दर्शनं तु अलौकिकप्रक्रियायां वर्तते इति एकम् अस्ति खलु। अलौकिकप्रक्रियायाम् अण्प्रत्ययः कार इति कृदन्तं वर्तते इति कृत्वा कुम्भयोगः नस् इति परिवर्त्यते। बहुजनेभ्यः अनन्तरं कर्तृकर्मणो कृति दृष्टवन्तः। अपि च अत्र सुपोधातु प्रातिपदिकयोः इत्यनेन ङस् अपि लुप्यते अण् अपि लुप्यते इति वा? अण् न लुप्यते, अण् न लुप्यते, अण् योगः एव कार इति प्रातिपदिकः अभवत् न। कृदन्तपदमस्ति अण् इति प्रत्यय, कृत् प्रत्ययः। अण् न लुप्यते, अण् योजयित्वा कार इति रूपं लभ्यते तत्र। कुम्भयोगः नस् योगः कार इति अस्ति। कार इत्यस्मात् सुप्रत्ययस्य विधानं न जातम्, तदेव अतिङ् इति उक्तं खलु, उपपदम् अतिङ्, अतः कृदन्तप्रातिपदिकमेव अस्ति, अतः उत्तरपदे सुबन्तस्य लुप् न भवति अत्र। अस्तु अस्तु भगिनि, यदि कुम्भकारः इति विसर्ग भवेत् तद् सुप्रत्ययस्य योजनम् अस्ति। तद् किं पुनः वदतु, न श्रूयते। कुम्भकार इति प्रातिपदिकं सुप्रत्यय यदि योजयामः तत्र कुम्भकारः इति भवति। तत् पश्चात् तत् वयं वदामः इति सुबन्तं पदमस्ति, सुप् योजितमस्ति। तदनन्तरं साधनानन्तरं तत्र सुप्रत्ययस्य योजनं भवति, परन्तु तत्तु सर्वत्र भवति, तत्र क्लेशः नास्ति, सर्वत्र एवमेव भवति। समासस्य प्रातिपदिकनिर्माणं यदा जायते तदनन्तरं सुप्रत्ययस्य योजनं सर्वत्र भवति, तत्र भेदः नास्ति। अत्र भेदः अस्ति इति न, सर्वत्र तत्तु भवति। अत्र तु उत्तरपदं सर्वदा सुबन्तं भवति, अत्र उत्तरपदं सुबन्तं नास्ति इत्येव भेदः। उत्तरपदं सुबन्तं नास्ति, कृदन्तमस्ति। षष्ठीविभक्तिः, षष्ठीविभक्तिः तत्तु कुम्भम् अत्र न भवति, कुम्भं न भवति। कुम्भमेव कर्मणः षष्ठी, तावदेव कुम्भमेव अत्र, कुम्भम् इति एव बोधः एव तत्र, परन्तु कर्मणः षष्ठी अत्र। तत्र कुम्भम् इति एव आगच्छति। भवती कर्तृकर्मणो कृति न पठितवती खलु, अतः क्लेशः अस्ति भवत्याः अवगमने। तत्र किञ्चित् पठतु कर्तृकर्मणो कृति इत्यस्य। अस्तु अस्तु भगिनि। अस्तु, तर्हि इदानीम् अग्रे गच्छामः। अनिमा भगिनी पठति वा अग्रे? आं भगिनि। यदि वयं कार इति शब्दात् सुबुत्पत्तिं कृत्वा कारः इति सुबन्तपदं निर्मास्यामः तर्हि अत्र कुम्भस्य कारः कुम्भकारः इति षष्ठीतत्पुरुषसमासः प्राप्तो भविष्यति। षष्ठीसमासस्तु विभाषा अथवा विकल्पाधिकारे अस्ति, अतः पक्षे कुम्भं करोति इति वाक्यस्यापि प्रयोगः भवेत्। किन्तु लोके कुम्भकार इत्यस्य स्थाने कुम्भं करोति इति कश्चिदपि न वदति, अतः अयं प्रयोगः अनिष्टः अस्ति। पक्षे एतादृशवाक्यस्य वारणाय एतस्याः परिभाषायाः प्राक् सुबुत्पत्तेः बलेन षष्ठीसमासं परत्वात् बाधित्वा सुबुत्पत्तेः पूर्वमेव नित्य उपपदसमासः क्रियते। तेन कदापि कुम्भकार इत्यस्य कृते कुम्भं करोति इति वाक्यप्रयोगः न जायते। एवं प्रकारेण सुबुत्पत्तेः पूर्वमेव गति उपपदयोः समाससिद्धः भवति। अत्र वयं पूर्वम् उक्तवन्तः उपपदसंज्ञा अस्ति चेत्, इत्युक्ते इदानीं कर्मणि अण् इति अस्ति, तत्र कर्मसंज्ञा अस्ति चेदेव कृ धातोः योगः प्रत्ययेन योगः भवति इति।
यदि वयं तदा न कुर्मः कार इति पृथक् एव सुबुत्पत्तिः भवति तदा कारः इति सुबन्तेन सह कुम्भ इति पदस्य योगः भवति चेत् कुम्भस्य कारः कुम्भकारः इति षष्ठी तत्पुरुषसमासः अपि प्राप्तः भविष्यति। षष्ठी तत्पुरुषसमास विधायकं सूत्रं परत्वात् तथैव प्रवर्तते, न तु उपपदसंज्ञा विधायकं सूत्रं। तत्र तु विभाषा अधिकारः अस्ति, षष्ठीसमासः अस्ति चेत् विभाषा विकल्पेन कुम्भं करोति इत्यपि रूपं भवति लोके, परन्तु तादृशं वयं न पश्यामः। अतः विकल्पेन षष्ठीसमासः तु न भवत्येव इति अनुमानं भवति। अपि च अयं प्रयोगः अनिष्टः अस्ति इत्यतः अस्मिन् उपपदसंज्ञविधायकं सूत्रम् एव प्रवर्तते इति वयं ज्ञातुं शक्नुमः। तद् कथं भवति चेत् कारः इति सुबन्तं न भवति, तत् प्रातिपदिकरूपेण एव भवति इति ज्ञातुं शक्नुमः। परिभाषा अस्ति गतिकारक उपपदानां कृद्भिः सह समासवचनं प्राक् सुबुत्पत्तेः इति परिभाषा अस्ति। अतः तस्य बलेन षष्ठीसमासस्य प्रयोगः न भवति इति तद् बाधित्वा उपपदसंज्ञविधायकं सूत्रमेव कार्यं करोति इति लिखितमस्ति अत्र। अतः इदानीं कारः इति सुबुत्पत्तेः प्रागेव समासः उपपदसमासः भवति। परिभाषायाः बलेन एव एतत् कर्तुं शक्नुमः वयम्। समीचीनं भगिनि, समीचीनम्। इत्युक्ते तत्र उत्तरपदं सुबन्तं वर्तते चेत् तदानीं षष्ठीसमासस्य प्रसङ्गः भविष्यति इति कृत्वा अपि अत्र उत्तरपदं सुबन्तं न भवति, केवलं प्रातिपदिकं भवति, कृदन्तं प्रातिपदिकं भवति। अतः अत्र विभाषा इति न भवति, नित्यसमासः। अपि च एतादृशप्रयोगः सूत्रेण एव साक्षात् लभ्यते, उपपदम् अति इति सूत्रेण एव लभ्यते। तत्र परिभाषायाः प्रयोगः अपि दृश्यते। भाष्यकारः तु परिभाषायाः आवश्यकता नास्ति इत्येव वदति, परन्तु लोके तु परिभाषायाः प्रयोगः दृश्यते। अतः गतिकारक उपपदानां कृद्भिः सह समासवचनात् पूर्वम् इति अस्ति खलु, सुबुत्पत्तेः प्राक् इति अस्ति। अतः लोके तु कुम्भं करोति इति प्रयोगः नास्ति, कुम्भकारः इत्येव प्रयोगः अस्ति। अयं समासः नित्यसमासः। गतिसमासस्य प्रसङ्गे अपि उत्तरपदं कृदन्तमेव भवति, उपपदसमासस्य विषये अपि उत्तरपदं कृदन्तमेव भवति। अस्तु भगिनी, इदानीं कोऽपि प्रश्नः पृच्छति, सः किं करोति, सः कुम्भं करोति इति वयं न वदामः किम्? सः किं करोति इति चेत् सः कुम्भकारः इति वयं वदामः। अस्तु, धन्यवादः। सः किं करोति इति चेत् अध्यापकः यः पाठं पाठयति तदानीं वयं किं वदामः, सः अध्यापकः अस्ति, शिक्षकः अस्ति इति वदामः खलु। तत्र वयं किं वदामः, यः शिक्षां ददाति सः इति एवं रीत्या वदामः वा? न, सः किं करोति, सः अध्यापनं करोति, इदानीं किं करोति इति चिन्ता। किं करोति इति चेत् वयं वदामः सः अध्यापकः अस्ति। अस्तु खलु। सः किं करोति इति चेत् सः छात्रः अस्ति इत्येव वयं वदामः खलु। इति छात्रः अस्ति, छात्रः इत्यस्य स्थाने वयं वदामः यः शालायां गत्वा यः पठनं करोति सः इति एवं रीत्या वदामः वा? आङ्ग्लभाषायामपि एवमेव खलु। वाट् इस् हि डूयिङ्ग्? हि इस् अ स्टूडेण्ट्, हि इस् अ टीचर्, हि इस् अ पाटर्। सः किञ्चित् किमपि करोति इदानीं, सो तत् किम् अस्ति इति जिज्ञासायाम् इति प्रश्नः अस्ति चेत् आङ्ग्लभाषायाम् एवमेव वदामः खलु, वाट् यु डू, तादृशं न, वाट् इस् हि डूयिङ्ग् नौ इति तादृशं भवति किल।
वाट् इस् he doing now means he is a student, he is a teacher. एवमेव वदामः खलु. he is teaching, he is learning, तादृशं भवति किल. न तत्तु इतोपि विवरणमस्ति चेत् तदानीम् एवं वदामः. यदि कोऽपि न अवगच्छति स्टूडेण्ट् इत्युक्ते किम् इति चेत् तदानीं वयं वदामः ओ he goes to school, he learns like that. But generally speaking एवमेव वदामः खलु. he is a student, he is a teacher, he is a potter, he is a scientist इति नामकरणम् अस्ति खलु सर्वत्र. एवं कुम्भकारः इति एक नामकरणम् अस्ति. यः कुम्भं करोति तस्य नामकरणम् अस्ति कुम्भकारः. यदि तत्र कोऽपि न जानाति तर्हि सः प्रायः एवं वदति कुम्भं करोति इति सः कुम्भकारः, कुम्भं करोति सः इति. अस्तु, अवगतम्. क्षम्यताम्, इत्युक्ते अत्र यदा किं व्यस्तप्रयोगः अस्ति, इदानीं सीतापतिः इति वदामः चेत् सीतायाः पतिः तत्र गच्छति इति वक्तुं शक्यते, किन्तु अत्र तदा न वक्तुं शक्नुमः. कुम्भं करोति तत्र गच्छति इति न वक्तुं शक्नुमः. कुम्भं करोति सः, यः कुम्भं करोति सः गच्छति इति तथा न वदामः. एतादृशप्रयोगः नास्ति. अन्तिमपरिच्छेदे षष्ठीसमासस्तु विभाषा विकल्पः अधिकारे अस्ति. एतत् सर्वं किमर्थं भगिनि? उपरि तु भवत्या दत्तं खलु सन्नियोगशिष्टा वर्तते, अतः कुम्भस्य कारः इति विग्रहवाक्यं न सम्भवति इति. इदानीं परन्तु पश्यतु, कुम्भस्य कारः इति न सम्भवति, यतोहि तत्र कारः इति शब्दः नास्ति. तत्र कार इति कृदन्तं वर्तते, अतः कुम्भस्य कार इति न भवति. परन्तु अत्र उत्तरपदमपि सुबन्तं यदा भवति, कारः इति पदं यदा भवति, अनन्तरं पूर्वपदं कुम्भस्य इति अस्ति चेत् तदानीं षष्ठीसमासः सम्भवति. उत्तरपदं सुबन्तं वर्तते चेदेव एतादृशक्लेशः. यतोहि इदानीम् अत्र पश्यतु, कर्तृकर्मणो कृतिः इत्यस्य एकम् उदाहरणं वदतु. किमस्ति तत्र उदाहरणं? कृष्णः करोति, कृष्णः सृष्टिं करोति, अथवा किमस्ति, कृष्णः करोति तर्हि कृष्णस्य कृतिः इति अस्ति खलु. कृष्णस्य कृतिः इति यदा वयं वदामः, तत्र कृष्णस्य कृतिः इति षष्ठीसमासः अस्ति खलु. कृष्णकृतिः इति कृतिः इति कृदन्तं वर्तते, कृष्णस्य इति षष्ट्यन्तं वर्तते, कर्ता वर्तते. इदानीं किमस्ति, कृष्णः जगत् करोति इति एवं कर्म अपि भवितुमर्हति. तत्र कुत्रचित् कर्म इति अस्ति चेत् षष्ठीसमासः न भवति इति एवम् अस्ति. तत् त्यजतु. परन्तु कृष्णस्य कृतिः इति यदा वदति तदानीं षष्ठीसमासः एव जायते खलु. कृतिः इति सुबन्तं वर्तते, कृष्णस्य इति कर्तुः षष्ठी, कृष्णस्य कृतिः, कृष्णकृतिः इति समासः. एवम् अत्र उत्तरपदं कारः इति पदं सुबन्तं वर्तते, पूर्वपदं कृष्णस्य इति वर्तते चेत् षष्ठीसमासः एव जायते खलु. आवा, कार इति तु सुबन्तं नास्ति खलु. न, यदि सुबन्तम् अस्ति तदानीं, सुबन्तं नास्ति चेत् क्लेशः नास्ति. तदर्थमेव अत्र उक्तं, यदि वयं कार इति शब्दात् सुबुत्पत्तिं कृत्वा कारः इति सुबन्तपदं निर्मास्यामः इति दत्तमस्ति खलु. एवं वयं वदामः चेत् तदानीं कुम्भस्य कारः इति भविष्यति. यदि कारः इति उत्तरपदं सुबन्तं वर्तते तदानीमेव एतादृशक्लेशः. कार इति उत्तरपदं सुबन्तं नास्ति, उपपदसमासे कार इति कृदन्तं वर्तते इति वयं जानीमः. परन्तु यदि एवम् अस्ति चेत् एतादृशक्लेशः अपि भवितुमर्हति इति. स्वातन्त्र्येण कार इत्यस्य तु उपयोगः नास्ति खलु लोके. कारः इति शब्दः अस्ति लोके, कारः इति भिन्नं पदं वर्तते लोके. कारः इति भिन्नं अस्ति पदं वर्तते. तत्र तु भिन्नप्रत्ययः अस्ति, प्रायः घञ् अथवा किमपि भवेत्. भगिनी, एकः प्रश्नः. तत्र अन्तिमवाक्ये तत्र परिभाषायाः बलेन षष्ठीसमासं परत्वात् बाधित्वा इति उक्तं.
परत्वात् तत्र परिभाषा कदापि तत्र परत्वात् बाध्यते वा तत्र तत् अवगतं मया तत्र किमस्ति भगिनि पक्षे एतादृशवाक्यस्य वारणाय एतस्याः परिभाषायाः प्राक् इत्युक्ते तत्र यतोहि उपपदम् अतिङ् इति सूत्रस्य प्रसङ्गे पठितं खलु इदं परिभाषा इयं परिभाषा अतः उपपदम् अतिङ् इति सूत्रं परं वर्तते इति कृत्वा परत्वात् षष्ठी समासं बाधते इति ओ एवं वा अस्तु अस्तु भगिनि यत्र परिभाषा पठिता तत्र अस्तु अस्तु समीचीनं तत्तु समीचीनं सम्यक् अस्ति अस्तु अत्रैव स्थगनं कुर्मः समयः अतीतः कोऽपि प्रश्नः अस्ति वा इतोपि अस्तु तर्हि धन्यवादः नमस्कारः भगिनी तृतीय अध्याये प्रथमपादे धातो अधिकार चतुर्थपादे चतुर्थ अध्यायस्य अन्त्यं पर्यन्तम् इति द्रष्टव्यं न चतुर्थ अध्याये न तृतीय अध्यायस्य अन्तपर्यन्तं तृतीय अध्यायस्य अन्तं अस्तु चतुर्थ अध्याये तु भिन्नमस्ति अत्र तु सुबुत्पत्ति सर्वं भवति खलु स्त्रीप्रत्ययः सुबुत्पत्ति स्त्रीप्रत्ययः सर्वम् अस्तु धन्यवादः अस्तु तर्हि धन्यवादः धन्यवादः भगिनि नमस्कारः धन्यवादः